एकादशस्कन्धः अथ चतुर्दशोऽध्यायः 14th chapter रागं सौराष्ट्रम्। उद्धव उवाच वदन्ति कृष्णश्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यम् उदाहो एकमुख्यताया भवतोता हृदस्वामिन् भक्तियोगो नपेक्षितः यदस्य सर्वतः सङ्गं येन त्वय्या विषेन्मनः। श्रीभगवानुवाच कालेन नष्टा प्रलये वाणीयं वेद संहिता मया आदौ ब्रह्मणे प्रोक्ता धर्मो यस्य मदात्मकः तेन प्रोक्ता च पुत्राय मनवे पूर्वजाय ततो मृग्वादयो गृह्णन् सप्त ब्रह्म महर्षयः तेभ्यः पृथभ्यः तत्पुत्रा देवदानवगुह्यकाः मनुष्या सिद्धगन्धर्वाः सविद्याधरचारणाः किं देवा किन्नरा नागा रक्षः किं पुरुषादयः मत्स्यः तेषां प्रकृतयः रजः सत्त्वतमो भुवः याभिर्भूतानि विद्यन्ते भूतानामतयस्तथा यथा प्रकृति सर्वेषां चित्रावाजस्रवन्तिः एवं प्रकृति वैचित्र्यात् विद्यन्ते मतयो नृणाम् पारम्पर्येण केषाञ्चित् पाखण्डमतयो परे मन्माया मोहितधियः पुरुषाः पुरुषर्षभ श्रेयो वदन्ति अनेकान्तं यथा कर्म यथा रुचि धर्ममेकेशश्चान्ये कामं सत्यं दमं शमम् अन्ये वदन्ति स्वार्थं वा ऐश्वर्यं त्यागभोजनं केचिद्यज्ञ तपोदानं व्रतानि नियमान्यमान् आद्यन्तवन्तैवेषां लोकाः कर्म विनिर्मिताः दुःखोदर्कान्तमोनिष्टाः क्षुद्रानन्दाः सुजार्पिताः मय्यर्पितात्मनः सभ्य निरपेक्षस्य सर्वतः मया आत्मना सुखं यत्तत् कुतः स्याद् विषयात्मनाम् अकिञ्चनस्य दान्तस्य शान्तस्य समचेतसः मया सन्तुष्टमनसः सर्वा सुखमया दिशः न पारमेष्ट्यं न महेन्द्रदिष्ट्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धिः अपुनर्भवं वा मय्यर्पितात्मेच्छति यद्विनान्यत् न तथा मे प्रियतम आत्मयोनिः न शङ्करः न च सङ्कर्षणो न श्रीः नैवात्मा च यथा भवान् निरपेक्षं मुनिं शान्तं निर्वैरं समदर्शनम् अनुव्रजाम्यहं नित्यं पूययेत्यङ्घ्रिरेणुभिः निष्किञ्चना मय्यनुरक्तचेतसः शान्ता महान्तः अखिल जीववत्सलाः कामैरनालब्धधियो जुषन्ति यत् तन्नैरपेक्ष्यं न विदुः सुखं मम बाध्यमानोऽपि मद्भक्तः विषयैरजितेन्द्रियः प्रायः प्रगल्भया भक्त्या विषयैर्नाभिभूयते यथाग्निः सुसमृद्धार्चिः करोति येदांसि भस्मसात् तथा मद्विषया भक्तिः उद्धवेनांसि कृत्स्नशः न साधयति मां योगो न साङ्ख्यं धर्म उद्धव न स्वाध्यायस्तपस्यागः यथा भक्तिः ममोर्जिताया भक्त्याहमेकया ग्राह्यः श्रद्धयात्मा प्रियस्तता भक्तिः पुनाति मन्निष्ठाया स्वपाकान् अपि सम्भवात् धर्मसत्यतयोपेत विद्यावादपसान्विता मद्भक्त्या भेदमात्मानं न सम्यक् प्रपुनाति कथं विना रोमहर्षं द्रवदा चेतसा विना आनन्दाष्टुकलया शुष्येद् भक्त्या विनाशयः वागद्गदा द्रवते यस्य चित्तं रुदति अभीक्ष्णं हसति क्वचिच्च
विलज्ज उद्गायति नृत्यते च मद्भक्तियुक्तो भुवनं पुनाते यथा अग्निना हेममलं जहाति ध्वातं पुनः स्वं भजते च रूपम् आत्मा च कर्मानुशयं विधूय मद्भक्तियोगेन भजत्यथो माम् यथा यथात्मा परिवृज्यते सु मत्पुण्यगाथा श्रवणादिधाने तथा तथा पश्यति वस्तु सूक्ष्मम् चक्षुर्यतेवाञ्जन संप्रयुक्तम् विषयान् ध्यायतश्चित्तम् विषयेषु विषज्यते माम् अनुस्मरतः चित्तम् मय्येव प्रविलीयते तस्मादसदभिध्यानो यथा स्वप्नमनोरथम् हित्वा मयि समाधत्व मनोमद्भावभावितम् स्त्रीणां स्त्रीसङ्गिनां सङ्गम् त्यक्त्वा दूरत आत्मवान् क्षेमे विविक्त आसीनः चिन्तयेन् माम् अतन्त्रितः न तथास्य भवेत् क्लेशः बन्धश्चान्यः प्रसङ्गतः योषित्सङ्गात् यथा पुंसः यथा तत्सङ्गि सङ्गतः उद्धव उवाच यथा त्वाम् अरविन्दाक्ष यादृशं वा यदात्मकम् ध्यायेन् मुमुक्षरे तन्मे ध्यानं त्वं वक्तुमर्हसि श्रीभगवानुवाच सम आसन आसीनः समकायो यथा सुखम् अस्तौ उत्सङ्ग आधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधयेन्मार्गम् पूरकुम्भकरे चकैः विपर्ययेनापि शनैः अभ्यसे निर्जितेन्द्रियः हृद्यविच्छिन्नमोङ्कारं घण्टानादं विसोर्णवत् प्राणेनोदीर्यतन्नाथ पुनः संवेशयेत् स्वरम् एवं प्रणव संयुक्तं प्राणमेव समभ्यसेत् दश कृत्वा त्रिशवनम् मासादिर्वाग्जितानिलः हृत्पुण्डरीकमन्तस्थौ ऊर्ध्वनालमधो मुखम् ध्यात्वोर्ध्वमुखमुन्निद्रम् अष्टपत्रं सकर्णिकम् कर्णिकायां यसेत् सूर्यसोमाग्नि उत्तरोत्तरम् वह्निमध्ये स्मरे रूपम् ममैतद्ध्यानमङ्गलम् समं प्रशान्तं सुमुखम् दीर्घचारु चतुर्भुजम् सुचारु सुन्दरग्रीवम् सुकपोलं सुचिस्मितम् समानकर्णविन्यस्त स्फुरन्मकरकुण्डलम् हेमाम्बरं घनश्यामं श्रीवत्स श्रीनिकेतनम् शङ्खचक्रगदा पद्म वनमाला विभूषितम् नूपुरैः विलसत्पादम् कौस्तुभप्रभयायुतम् द्युमत्किरीटकटक कटिसूत्रागदायुतम् सर्वाङ्गसुन्दरम् हृद्यम् प्रसाद सुमुखे क्षणम् सुकुमारम् अभिध्यायेत् सर्वाङ्गेषु मनोददत् इन्द्रियादीन्द्रियार्थेभ्यः मनसा आकृष्य तन्मनः बुद्ध्या सारथिनाधीनः प्रणयेन्मयि सर्वदः तत्सर्वव्यापकं चित्तम् आकृष्यैकत्र धारयेत् न अन्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखम् तत्र लब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तच्च त्यक्त्वा मदारोः न किञ्चिदपि चिन्तयेत् एवं समाहितमतिः मामेव आत्मनमात्मने विचष्टे मयि सर्वात्मन् ज्योतिः ज्योतिषि संयुतम् ध्यानेन इत्थं सुतीव्रेण युञ्जतो योगिनो मनः सन्न्यास्यत्याशु निर्वाणम्
द्रव्य ज्ञान क्रिया भ्रमः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्दशोऽध्यायः। श्री अरये नमः, श्री अरये नमः, श्री अरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।